ततः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। श्रीगुरुभ्यो नमः। अत्र समुपस्थितेभ्यः पूज्येभ्यः सह संघाध्यक्षचरणेभ्यः अस्माकं विश्वविद्यालयस्य प्रतिकुलाधिपतचरणेभ्यः अन्येभ्यो ब्रह्मचारी महाराजेभ्यः ज्येष्ठेभ्यः आचार्यपादेभ्यः मम सश्रद्धं प्रणामाः। अत्र मया महाकवि माघविरचितस्य शिशुपालवध महाकाव्यस्य संक्षेपतः परिचयः प्रदास्यते। पंचसु महाकाव्येषु महाकवि माघविरचितम् इदं शिशुपालवध महाकाव्यम् अन्यतमम्। तस्य रचयिता महाकवि माघः। तत्र 20 सर्गाः सन्ति। श्रीकृष्णः नायकः। वीररसप्रधानम् इदं महाकाव्यम्। अस्य उपजीव्यग्रन्थः महाभारतम्। तस्य सभापर्वणः 33 सर्गात् आरभ्य 45 सर्गं यावत्। अत्र यत् मङ्गलमस्ति तत् वस्तुनिर्देशात्मकं मङ्गलं। त्रिविधमङ्गलेषु इदं वस्तुनिर्देशात्मकं। श्रियः पतिः श्रीमति शासितुं जगत् जगन्निवासः वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। अत्र मङ्गले नारदः श्रीकृष्णस्य समीपम् आगच्छति शिशुपालविषये वक्तुम्। अयं प्रसङ्गः अनेन मङ्गलेन उच्यते, अतः इदं वस्तुनिर्देशात्मकं मङ्गलम्। अत्र चतुर्थे सर्गे उपजातिः वसन्ततिलका पुष्पिताग्रा द्रुतविलम्बितं शालिनी पथ्या इति बहूनि छन्दांसि तत्र सन्ति। अतः अयं सर्गः नानावृत्तमयः सर्गः। महाकाव्यलक्षणेषु इदमपि एकमस्ति। अतः चतुर्थे सर्गे बहूनि छन्दांसि दृश्यन्ते। महाकाव्यलक्षणं बहुधा विचारितम्, अतः इदं महाकाव्यम् एव अस्ति, अतः तन्नत्र विचार्यते। माघस्य संक्षिप्तः परिचयः। यथा अन्येषु महाकविषु विविधानि मतानि सन्ति, तथा माघविषयेपि बहूनि मतानि सन्ति। तथापि सर्वपण्डितसम्मतम् इदं मतमस्ति। सप्तमशतकान्तिमभागात् अष्टमशतकादिभागः तस्य कालः। तस्य देशः गुजरातप्रदेशस्य श्रीमालनगरं। तस्य एका एव कृतिः शिशुपालवधं महाकाव्यम्। अधुना अस्य महाकाव्यस्य सारः प्रस्तूयते। तत्र इत्थमस्ति। प्रथमसर्गे नारदः आकाशमार्गात् आगच्छति। श्रीकृष्णः द्वारकायां स्वभवने तिष्ठति। तत्र आगत्य नारदः श्रीकृष्णं प्रति कथयति, शिशुपालः इति कश्चिदस्ति, सः सर्वान् बहु पीडयति। अयमेव शिशुपालः पूर्वजन्मसु रावणः आसीत्। तदा भवान् एव रामरूपेण तं हतवान्। सः एव हिरण्यकशिपुः आसीत्। तदा भवान् एव नृसिंहरूपेण तं हतवान्। अधुना अयं शिशुपालः अस्ति, भवान् तस्य वधाय यत्नं करोतु। तदा श्रीकृष्णः कथयति ओम् इति। अयमेव प्रथमसर्गस्य विषयः। ततः श्रीकृष्णः अन्तः प्रविशति। तदा श्रीकृष्णस्य मनसि काचित् चिन्ता आगता, यद् युधिष्ठिरः तत्र राजसूययज्ञं करोति, तदर्थम् आमन्त्रणं कृतवान्। अपि च चेदिराजवंशे अयं शिशुपालः अस्ति, तस्य वधः कर्तव्यः, कुत्र गन्तव्यं। तदा उद्धवः बलरामः ताभ्यां सह विचारं करोति। तत्र बलरामः श्रीकृष्णं कथयति, भवान् शिशुपालस्य वधाय गच्छतु। उद्धवः बहुयुक्तिभिः तस्य मतं खण्डयित्वा, तत्र राजसूययागे एव भवान् गच्छतु, तत्र शिशुपालः अपि आगमिष्यति, तत्रैव तस्य वधोऽपि भविष्यति। यतोहि अपराधशतं क्षम्यमिति भवता उक्तं, तत्र अपराधशतं भविष्यति। अपराधशतविषये प्रसङ्गः महाभारतात् तत्र स्वीकृतः। महाभारते कश्चित् प्रसङ्गः संक्षेपतः उच्यते। तत्र शिशुपालस्य यदा जन्म अभवत् तदा तस्य 4 हस्ताः
त्रीणि नयनानि अपि च सः रासववत् उच्चैः रुरोद। तद्दृष्ट्वा तस्य माता बहु भीता जाता। तदा तं त्यक्तुं सा उद्यता। तदा आकाशवाणी जाता, यदा अस्य पुत्रस्य सम्प्रति मृत्युकालः नागतः, अस्य पुत्रस्य हन्ता कृष्णः सः जातः। तदा तस्य मात्रा उक्तं, कः अस्य हन्ता भविष्यति, कथं ज्ञायते? तदा उक्तं, यस्य अंके अस्य अतिरिक्तानि हस्तद्वयम् अथ च तृतीयं नेत्रमेकं पतिष्यन्ति, सः एव अस्य हन्ता भविष्यति। एतादृशम् अद्भुतं पुत्रं द्रष्टुं तस्य राज्ये ये अन्ये राजानः तत्र तत्र आसन्, ते सर्वेपि आगच्छन्ति। सर्वेषां स्वाङ्के तं पुत्रं सः ददाति। यदा श्रीकृष्णः बलरामः तत्र आगतौ, तदा श्रीकृष्णस्य स्वाङ्के यदा तं पुत्रं स्थापयति, तस्य अंके तस्य हस्तद्वयम् अतिरिक्तम् एकं च नेत्रं पतितं। तद्दृष्ट्वा तस्य माता भीता सञ्जाता। तदा श्रीकृष्णेन उक्तम्, अस्तु, यदा तस्य अपराधशतं भविष्यति तावत्पर्यन्तं तस्य अपराधशतं शाम्यं, ततः अधिकम् अपराधः क्रियते चेत् तस्य हननम् अहं करिष्यामि इति श्रीकृष्णः तथा उक्तवान्। स एव प्रसङ्गः प्रकृते उद्धवेन श्रीकृष्णं प्रति उक्तः। अयं प्रसङ्गः द्वितीयसर्गे वर्तते। इदानीं श्रीकृष्णः द्वारकापुरीतः हस्तिनापुरं प्रति गच्छन् अस्ति। द्वारकापुरी सम्प्रति गुजरात प्रदेशे, तत्र अधुना उच्यते समुद्रस्य अधः वर्तते, तत्र अस्ति। हस्तिनापुरम् उत्तरप्रदेशे तावत् गन्तव्यम्। अतः तस्य गमनवर्णनम् अत्र प्रारब्धं, समुद्रस्य वर्णनं प्रारब्धं। सः विषयः तृतीयसर्गे वर्तते। यदा सः गच्छति तदा पथि रैवतकपर्वतः अस्ति। तस्य रैवतकपर्वतस्य वर्णनं, सम्प्रति सः पर्वतः गिरिनार् पर्वतः अथवा गिरनार् पर्वतः इति उच्यते गुजरात प्रदेशे। सः पर्वतः तत्र वर्णितः। अयं विषयः चतुर्थसर्गे। तस्य पर्वतस्य सौन्दर्यं दृष्ट्वा श्रीकृष्णः अथ च तेन सह ये यादवाः गच्छन्तः आसन्, ते तत्र रात्रौ निवासं करिष्यामः इति चिन्तयित्वा तत्रैव स्थितवन्तः। अतः रैवतकपर्वते निवासः पञ्चमसर्गे निरूपितः। यदा श्रीकृष्णः रैवतकपर्वते अस्ति, तदा षड् ऋतवः तत्र आगताः श्रीकृष्णं द्रष्टुम्। अतः तत्र षड् ऋतुवर्णनं षष्ठे सर्गे वर्तते। तत्र पर्वते यदा ते सन्ति तदा वने विहारं करोति। वनविहारवर्णनं सप्तमे सर्गे। नद्यः आसन्, तेषु नदीषु जलविहारः वर्णितः। जलविहारवर्णनम् अष्टमसर्गे। इदानीं सूर्यः अस्तं गच्छति, अतः सूर्यास्तवर्णनं नवमसर्गे। रात्रौ ते सर्वे मद्यपानादिकं कुर्वन्ति, तत्र शृङ्गारः अपि वर्णितः। मद्यपानवर्णनं दशमसर्गे। इदानीं प्रभातः भवति, प्रभातवर्णनम् एकादशसर्गे। एते विषयाः एतेषु सर्गेषु वर्णिताः। इदानीं रैवतकपर्वतात् प्रस्थानम् आरब्धं। मध्ये यमुना अपि पतिता उत्तरप्रदेशे, तत्र यमुनावर्णनं द्वादशसर्गे। इदानीं हस्तिनापुरे आगमनं, भीमादिभिः अभिवादनं त्रयोदशसर्गे वर्णितम्। चतुर्दशसर्गे युधिष्ठिरः तत्र आगतः, श्रीकृष्णोऽपि आगतः। युधिष्ठिरस्य राजसूययज्ञारम्भाय श्रीकृष्णात् अनुज्ञाप्रार्थना, राजसूययज्ञस्य वर्णनम्, अन्ते श्रीकृष्णाय प्रदानेन यज्ञसमाप्तिः। तत्र अयं प्रसङ्गः, यतोहि अस्मादेव भागात् शिशुपालस्य वधः किमर्थम् इति आरभ्यते। वस्तुतः शिशुपालवधः अस्मात् आरभ्यते। तत्र भीष्मेण उक्तं, यः यज्ञेश्वर भगवान् विष्णुः सर्वेषां यज्ञेषु भवति, यदर्थं यज्ञः क्रियते सः साक्षात् भवतां यज्ञे उपस्थितः, अतः तस्मै आदौ अर्घ्यदानं भवतु। तदा युधिष्ठिरः तस्मै अर्घ्यप्रदानं कृतवान्। तद् वर्ण्यते, भीष्मोक्तं तदिति वचो निशम्य सम्यक् साम्राज्यश्रियमधिगच्छता नृपेण दत्तेर्घे महति महीभृतां पुरोऽपि त्रैलोक्ये मधुविद् अभूत् अनर्घ एव। अत्र अयं विशेषप्रयोगः, मधुविद् अभूत् अनर्घ एव। तस्मै अर्घ्यप्रदानं जातं, तथापि सः अनर्घः,
इत्युक्ते अर्घहीनः जातः इति कविः वर्णयति। अर्घप्रदाने कृतेपि अर्घहीनः कथम् अनर्घः इति किमर्थमुच्यते? तर्हि अत्र विरोधः प्रतीयते। अर्घप्रदाने सत्यपि अनर्घः, किन्तु अत्र यदि अर्घशब्दयोः समानार्थकत्वं स्वीक्रियते तर्हि विरोधः, किन्तु तत्र भेदः स्वीक्रियते चेत् विरोधः नास्ति। अर्घप्रदानं पुष्पादिनिर्मितम् अर्घप्रदानम् अनर्घशब्दस्य अमूल्यः, यस्य मूल्यं कदाचित् न सम्भवति, सः अनर्घः जातः। तर्हि अयं यः विरोधः सः चमत्कृतिं जनयति, सौन्दर्यं जनयति इति अयं विरोधाभासालङ्कारः अत्र प्रस्तुतः कविना। अयं 14 सर्गे विषयः। ततः 15 सर्गे शिशुपालस्य यदा अर्घप्रदानं जातं तदा शिशुपालः क्रुद्धः भवति। शिशुपालस्य श्रीकृष्णं प्रति अपलापः 15 सर्गे। यदा तद् भवति तदा शिशुपालस्य कश्चित् दूतः आगतः, सः श्लेषपूर्णवचनं कथयति। तद् वचनं श्रुत्वा एवं प्रतीयते श्रीकृष्णस्य तत्र वन्दनं क्रियते, किन्तु वस्तुतः तस्य वन्दनं न क्रियते, अपितु शिशुपालस्य वन्दनं क्रियते। तत्र श्लेषप्रयोगप्राचुर्यं दृश्यते, तत्रैव द्रष्टव्यं, बहु रमणीयं तत्र श्लेषप्रयोगाः दृश्यन्ते। ततः 17 सर्गे शिशुपाल यादव सैन्ययोः युद्धप्रस्तुतिः। ततः 18 सर्गे तयोः युद्धं। युद्धे ततः परस्मिन् 19 सर्गे शिशुपालसेनापतेः बाणासुरस्य पुत्रस्य वेणुदारिणः वधः भवति। ततः शिशुपालेन अक्षौहिणीसेनायाः प्रेषणं, श्रीकृष्णस्य युद्धे आगमनम्। अस्मिन् भागे महाकविना चित्रकाव्यस्य बहुधा प्रयोगः कृतः। यथा अत्र सर्वतोभद्रबन्ध, चक्रबन्ध, अर्धभ्रमकबन्ध, गोमुत्रिकाबन्धादि विविधबन्धप्रयोगः महाकविना कृतः, सः अत्र परं प्रदर्श्यते। चित्रकाव्यप्रयोगप्राचुर्यम् अत्र दृश्यते। ततः 20 सर्गे विविधास्त्रप्रयोगेनापि विफलेन शिशुपालेन उक्तेषु दुष्टवचनेषु क्रुद्धः श्रीकृष्णः सुदर्शनचक्रेण शिशुपालं हतवान्। शिशुपालस्य वधः भवति अन्तिमसर्गे। अयमस्ति अस्य विषयः संक्षेपतः। बङ्गभाषायां সংক্ষিপ্তরূপে শিশুপাল বধ মহাকাব্যের এটাই বিষয় যে শিশুপাল বধ বোঝাই যাচ্ছে শ্রীকৃষ্ণ শিশুপালকে বধ করেছিলেন। কখন সেই প্রসঙ্গটি বলা আছে সমগ্র মহাকাব্যে। যুধিষ্ঠির যখন রাজসূয় যজ্ঞ করেন, সেই যজ্ঞে শ্রীকৃষ্ণকে আমন্ত্রণ জানান, শ্রীকৃষ্ণ আসেন এবং তার সাথে শিশুপাল চেদিরাজের বংশ, সেখানকার রাজা, চেদি বংশের রাজা, তিনিও আসেন এবং সেই যজ্ঞে সমাপ্তিতে শ্রীকৃষ্ণকে প্রথম অর্ঘ্য প্রদান করা হয়। তাতে শিশুপাল ক্রুদ্ধ হয় এবং এমন একটা বচন ছিল যে শিশুপালের 100টা দোষ ক্ষমা করার যোগ্য। সে সেখানে যখন বহুধা অপলাপ করতে থাকে তাতে তার শত অপরাধ খণ্ডিত হয় এবং শ্রীকৃষ্ণ তাকে বধ করে। এই বিষয়টি 20টি সর্গের মধ্যে মহাকবি মাঘ শিশুপাল বধে বর্ণনা করেছেন। এখন এই যে বিষয়টা একটু আগেই বলা হলো, उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। कालिदासस्य उपमा भारवेः अर्थगौरवं दण्डिनः पदलालित्यं माघे त्रयः अपि गुणाः भवन्ति, उपमा अर्थगौरवम् अथ च पदलालित्यं। तत् कथं भवति तत्र एकेन श्लोकेन निदर्शनं, प्रतिश्लोकं निदर्शनं प्रदर्श्यते। यदा उपमा, तत्र प्रथमसर्गे अयं श्लोकः, सकाञ्चने यत्र मुनेरनुज्ञया नवाम्बुदश्यामवपुर्न्यवीक्षत जिगाय जम्बूजनितश्रियश्रियं सुमेरुशृङ्गस्य तदा तदासनम्। ज्ञायते एव, यदा नारदः तत्र आगतः, श्रीकृष्णः तत्र अस्ति, नारदं दृष्ट्वा श्रीकृष्णः उत्थितः। इदानीं नारदः वदति, भवान् अत्र उपविशतु, तस्य काञ्चनमय सिंहासनं वर्तते, तत्र श्रीकृष्णः उपविशति। तं विषयम् आधारीकृत्य अयं श्लोकः। इदानीं तद् आसनमस्ति सुवर्णमयं, श्रीकृष्णः कृष्णवर्णीयः। तत्र उपमा सादृश्यं दीयते, यथा सुमेरुशृङ्गः, सुमेरुपर्वतः सः उज्ज्वलः भवति, तत्र यदि जम्बूफलानि भवन्ति, जम्बूफलानि कृष्णवर्णीयानि भवन्ति, तर्हि कृष्णवर्णीय जम्बूफलशोभितः यथा मेरुशृङ्गः भवति,
तथा भवान् यदा तस्मिन् सिंहासने उपविशति तथा भाति यत् सुमेरुशृङ्गे जम्बूफलवत् भवान् अपि शोभते इति उपमायाः प्रयोगः। तदेव अत्र लिखितं काञ्चननिर्मिते आसने यदा नारदमुनेः अनुज्ञया नवजलधरश्यामलवपुः श्रीकृष्णः उपाविशत् तदा तदासनं जम्बूफलकृतशोभायुक्तस्य सुमेरुशृङ्गस्य शोभां जितवत्। तं जम्बूफलशोभाविशिष्टसुमेरुशृङ्गमपि तादृशशोभां जितवत् इति अत्र विचार्यते उच्यते। ततः अर्थगौरवम्। अर्थगौरवम् इत्युक्ते अर्थस्य आधिक्यं। तत्र विशेषतः कश्चिदर्थस्तु प्रतीयते, ततोपि अन्ये अर्थाः भवन्ति। यथा उदयशिखरिशृङ्गप्राङ्गणेष्वेषरिङ्गन् सकमलमुखहासं वीक्षितः पद्मिनीभिः विततमृदुकराग्रशब्दयन्त्या वयोभिः परिपतति दिवाङ्के हेलया बालसूर्यः। अत्र प्रभातवर्णनम् 11 सर्गे वर्तते। प्रभातवर्णनं कथमस्ति? तत्र यथा कश्चित् बालः क्रीडन् अस्ति, मातरं दृष्ट्वा बालः धावति, तदा अन्ये ये रमण्यः तत्र भवन्ति ते हसन्ति, बालः मातुः क्रोडे उपविशति। तथा यदा सूर्यः प्रातः उदेति, प्रातःकालीनसूर्यः बालसूर्यः, यतोहि तस्य प्रभावः औष्ण्यं तावत् न भवति। बालसूर्यः सः यथा गगने उदेति, गगने तस्य किरणानि तत्र भवन्ति, अपि च सूर्ये उदिते पद्मं प्रकाशते, तर्हि पद्मानि तत्र प्रकाशन्ति। पद्म अत्र रमणी सदृशम् अस्ति। तद्वत् यथा रमण्यः हसन्ति तथा पद्मानि प्रकाशन्ते। सूर्यः यथा गगने अस्ति, तस्य किरणानि तत्र गगने भवन्ति, यथा मातुः अङ्के सूर्यः बालसूर्यः उपविशति, तद्वदत्र अर्थगौरवम्। मातृपक्षे अथ च प्रभातपक्षे एवं तत्र अर्थस्य गौरवं तत्र प्रतिपादितम्। पदलालित्यम् इदं पदस्य सौन्दर्यं तथा पदप्रयोगः येन अस्य माधुर्यं ज्ञायते तावत्। यथा अतः अत्र अर्थस्य वैशिष्ट्यं नास्ति, पदस्य प्रयोगे वैशिष्ट्यं तदुच्यते। मधुरया मधुबोधितमाधवी मधुसमृद्धिसमेधितमेधया मधुकराङ्गनया मुहुरुन्मदध्वनिभृता निभृताक्षरमुज्जगे। अत्र मकारधकारयोः बहुधा प्रयोगः कृतः। अस्य पदलालित्यमिति उच्यते। वसन्तऋतौ कस्याचित् भ्रमर्याः गुञ्जनं कथं भवति तदत्र वर्ण्यते मकारधकाराभ्यां, मधुरया मधुबोधितमाधवी इत्यादिना। इदमस्ति पदलालित्यम्। एवं माघस्य काव्ये त्रयः अपि गुणाः सन्ति। माघस्य अपरमेकं नाम भवति घण्टामाघः। घण्टामाघः इति कथमुच्यते? तस्य तत्र श्लोकः वर्तते प्रभातवर्णने एव। उदयति विततोर्ध्वरश्मिरज्वावहिमरुचौ हिमधाम्नि याति चास्तं वहति गिरिरयं विलम्बि घण्टाद्वयं परिवारितवारणेन्द्रलीलाम्। अत्रापि प्रभातवर्णनं। यदा सूर्यः उदेति चन्द्रः अस्तं गच्छति, तदा सूर्यस्य किरणेन आकाशं व्याप्तमस्ति, अपि च तत्र रैवतकपर्वतः अस्ति। तर्हि तथा भाति यथा गजस्य गलप्रदेशे घण्टाद्वयं तत्र विलम्बि अस्ति, लम्बमानं वर्तते। द्वाभ्यां घण्टाभ्यां युक्तः गजराजः इव रैवतकः। पर्वतद्वयम् उपरि आकाशं, तर्हि आकाशस्य रक्तवर्णः अस्ति, अतः रज्जु इव रज्जुः इव अस्ति। तत्र घण्टाद्वयम् इत्युक्ते पर्वतद्वयं तदस्ति। अतः द्वाभ्यां घण्टाभ्यां युक्तः गजराजः इव अयं रैवतकः इति प्रभातवर्णनम्। अत्र घण्टापदमागतं विलम्बि घण्टाद्वयम्, अतः अयं घण्टामाघः इति तस्य नामान्तरमपि उच्यते। इदानीं कवेः प्रतिभा अत्र प्रस्तूयते। एकाक्षरश्लोकः इति यथा भारवेः तथा उक्तम्, अत्र तथापि। यतोहि भारविः तदनन्तरमेव माघः आगतः, अतः भारवेः काव्यरचनायां यथा शैली सा अत्रापि दृश्यते। मया अत्र एकस्य श्लोकस्य अर्थः प्रतिपाद्यते, यतोहि एते वर्णाः यथा सन्ति तद्दृष्ट्वा अर्थः अस्ति वा न वा इति संशयः भवति। किमस्य किम् उचितः अर्थः अस्ति वा नास्ति वा। अतः एकस्य उच्यते, अन्यत्र नास्ति, न उच्यते। यथा एकाक्षरश्लोकः ज्ञायते एव, दकारेण अयं श्लोकः रचितः। दा ददो
दुद्ददुद्दादि दादादो दूददीददः ददोः दुद्दादं दददे दुद्दे ददा ददददो ददः इति अस्ति। अत्र किमस्ति मुख्यतः दकारेण श्लोकः। इदानीं दकारघटिताः ये धातवः सन्ति तेभ्यः धातुभ्यः प्रत्ययान् कृत्वा एतादृशः श्लोकः रच्यते। कथं तदत्र द्रष्टुं शक्यते। यथा दाददः दद्यते इति दादः दादः दानं दददानि इति धातुः ततः कर्मणि घञ् तद्ददाति इति दाददः इत्युक्ते दानप्रदः। अयं श्रीकृष्णस्य विशेषणमस्ति। दाददः इत्युक्ते दानप्रदः। दुद्ददुद्दादि इति अस्ति। कथं दुत् उपतापः दुतं ददाति इति दुद्दः यः उपतापं ददाति इत्युक्ते खलः दुद्दः नाम खलः तेषां दुद्दानं दुत् इत्युक्ते खलानामपि उपतापः तर्हि दुद्ददुत् इति अस्ति। दुद्ददुतं ददते इति दुद्ददुद्दादि इत्युक्ते खलानामपि उपतापं ददाति इति दुद्ददुद्दादि दददानि धातोः निनिः इत्युक्ते खलजनानामपि तापजनकः अयं श्रीकृष्णः। तर्हि दाददो दुद्ददुद्दादि इदानीमस्ति दादादो दाह शुद्धिः। कथं दाह शुद्धिः तर्हि उक्तं दैप् शोधने इत्यस्मात् क्विप् प्रत्ययः क्रियते। तां ददते इति दादादः ततः दाददानि इति कर्मणि अन् इत्युक्ते दादादः इत्युक्ते शुद्धिप्रदः शुद्धिदः। ततः अस्ति दूददीददोः। कथं दूः परितापः। कथं दुङ् परितापे इत्यस्मात् क्विप् अतः दूः परितापः। तां ददाति इति दुदा दुष्टाः दुष्टाः परितापं ददति अतः दूदा दुष्टाः। दीः क्षयः दीङ्क्षये ततः क्विप् तां दत्ते इति दीदः इत्युक्ते क्षयप्रदः। तर्हि दूदः इत्युक्ते दूदाः इत्युक्ते दुष्टाः दीदः इत्युक्ते क्षयप्रदः। दूदानां दीदौ दुष्टमर्दकौ दोषो भुजो यस्य दोषो दोष शब्दः अस्ति भुजवाचकः दोषो भुजो यस्य सः दूददीददोः इत्युक्ते यस्य भुजौ दुष्टदमने समर्थौ तादृशः श्रीकृष्णः। ततः अस्ति ददा दददः। कथमस्ति ददन्ते इति ददाः दातारः न ददाः अददाः तेषाम् इत्युक्ते ददा ददानां द्वन्द्वः अस्ति ददाश्च अददाश्च ददा ददाः तेषां ददा ददानं ददः दाता ददा दद ददः इत्युक्ते ये दातारः सन्ति ये दातारः न सन्ति तेषां सर्वेषां सः दाता इति ददा दद ददः। अददः इति अस्ति। अददः इति कथम् अदन्ति इति अदभक्षणे इति धातुः पचाति ये खादन्ति बकासुरादयः तानपि द्यति दो अवखण्डने द्यति खण्डयति ये भक्षणं कुर्वन्ति असुराः तानपि द्यति खण्डयति सः वदति अददः असुरनाशकः इति तात्पर्यम्। इदानीं दुद्दे इति अस्ति। दुद्दे दुद्दे इति कथमस्ति दुतं दुःखं ददाति इति दुद्दः दुःखदः तस्मिन् दुद्दे शत्रौ दुद्दे इति शब्दस्य अर्थः शत्रुः तस्मिन् दुद्दां दुद्दाददं दुतं ददते दुद्दामं शस्त्रं दददाने कर्मणि अन् भवति दुद्दादम् इत्युक्ते शस्त्रं दददे दददानि इति धातुः कर्तरि लिट् भवति ददौ इत्युक्ते ज्ञानप्रदः खलानां तापजनकः शुद्धिदः दुष्टवञ्जकभुजः सर्वेषां दाता असुरनाशकः शस्त्रौ शस्त्रं ददौ शत्रु यः अस्ति तस्मिन् शस्त्रं ददौ हतवान् इत्यर्थः इति श्लोकार्थः। एवम् अस्य अर्थः अस्ति एवं नास्ति अनर्थकशब्दप्रयोगः इति न इति तात्पर्यम्। इदानीम् एकाक्षरपादः ज्ञायते एकस्मिन् पदे एकम् अक्षरं। कथं जजौ जोजाजि जिज्जाजि ते ततोति ततातितुत् भाभो भीभाभि भूभाभू रारा रीर रीररः युद्धस्य वर्णनं युद्धाय प्रस्थितस्य वर्णामस्य वर्णनं द्रष्टुं शक्यते। प्रतिपादम् एकमेकम् अक्षरं द्व्यक्षरश्लोकः द्वाभ्याम् अक्षराभ्यां सम्पूर्णश्लोकः रचितः। कथं भूरिभिर्भारिभि भीरैर्भूभारैरभिरेभिरे भेरीरेभिभिरभ्राभैरभीरु भिरिभैरिभाः। अत्र गजयोः
युद्धवर्णनं क्रियते द्वाभ्याम् अक्षराभ्याम्। अर्धप्रतिलोम लोमय यमकम्। अर्धप्रतिलोम यमकं कथं? वारणाग गभीरासा तस्य प्रतिलोम सारभीग गणारवा कारितारि बधा सेना नासेधा सेना वारितारिका। यत्र यदुवंशीय सेनानां युद्धप्रवेशः इति उच्यते। प्रतिलोमानुलोमपादः सम्पूर्णपादः तस्य प्रतिलोम अनुलोम यथा नानाजाव वजानाना सजनौघ घनोजसा परानिह हानिराप तान्वियात तयान्विता। एवं शिशुपालसेनानां यादवसेनानां समीपगमनं युद्धकालीन स्थितौ, यतोहि एते सर्वेपि श्लोकाः तत्र ऊनविंशे सर्गे यत्र युद्धवर्णनं तत्र सन्ति, अतः युद्धस्यैव सर्वे श्लोकाः। इदानीं बन्धप्रयोगः पूर्वस्मिन् दिवसे गोमूत्रिकाबन्धः उक्तः एव, तस्य अत्र प्रयोगः एकः तदुच्यते। प्रवृत्ते विकसद्ध्वानं साधनेप्य विषादिभिः बवृषे विकसद्दानं युधमाप्य विषाणिभिः। कथमस्ति अत्र भवद्भिः द्रष्टव्यं। प्रवृत्ते तथा अस्ति खलु, प्रवृत्ते विकसद्ध्वानम् एवं यः तथा उक्तं तथा अत्र गोमूत्रिकाबन्धः एवं अग्रेपि द्रष्टव्यं। चक्रबन्धप्रयोगः अत्र पूर्वमिदं न उक्तं। चक्रबन्धप्रयोगः कथमस्ति? सत्वं मान विशिष्टमाजिर भसादालम्ब्य भव्यः पुरो लब्धाघ क्षय शुद्धिरुद्धर तर श्रीवत्स भूमिर्मुदा मुक्त्वा काममपास्तभिः परमृग व्याधस्सनादं हरे एकौघै समकालमभ्रमुदयी रोपैस्तदा तस्तरे। इदानीं कथमस्ति बन्धः? चक्रवत् अस्ति, तद् द्रष्टव्यम्। इदानीं चक्रवत् कथमस्ति? एवं चक्रः दृश्यते। स त्वम् एवम् अस्ति। स त्वं मान विशिष्ट माजिर ततः भ सादालम्ब्य भव्यः पुरो एवं ततः लब्ध्वाघ क्षय शुद्धि रुद्धर मध्ये रकारः अस्ति। तर श्री वत्स भूमिर्मुदा एवं ततः मुक्त्वा काममापास्तंभो पर मृग व्याधः सनादं हरेर्। इदं एवमस्ति पादत्रयम्। अन्तिमः पाद इत्थमस्ति। एवं प्रकारेण अन्तिमवृत्तं यदस्ति तत्र अन्तिमः पादः स मा काल एवं कालमाश्रमो दयिरोपैस्ततस्तरुको घैः इति अग्रे पूर्वमस्ति। तथा अस्ति एकोघै समकाल, तर्हि एको इत्यतः अत्र एकौघैः समकाल एवमस्ति। इत्युक्ते अन्तिमः पादः अन्तिमवृत्तं यदस्ति तत्र कर्तव्यम्। अस्तु, इदं तु अस्ति। इतोपि अत्र वैशिष्ट्यं किं? कस्मिन् वृत्ते किं भवेत् इति उच्यते। यथा तत्र तृतीयं यद् वृत्तं तत्र शिशुपालवधः इति भवति। कथं शिशुपाल? तृतीयं वृत्तं मया अत्र कृतं। शिशुपालवधः एवं तदुच्यते। एवं तत्र वक्तव्यं। शिशुपालवधः तत्र अस्ति। अस्तु, महाकाव्यमिदम् इदमपि अत्र अस्ति षष्ठे। अत्र मया कृतं काव्यमिदं तथा अत्र द्रष्टव्यम्। अतः चक्रबन्धः सरलः नास्ति। एतैः कृतं, मया केवलं तत् दर्शितम्। अस्तु, अग्रे एकमस्ति मूर्जबन्धप्रयोगः। मूर्जपदस्य मृदङ्गः इति अर्थः। मृदङ्गे यथा भवति तथा। श्लोकः कथं? सा सेना गमनारम्भे रसेनासीदनारता तारनादजनामत्त धीरनागमनामया। यत् युद्धे युद्धोत्सुकानां सेनानां वर्णनमस्ति। कथं बन्धः अत्र कथमस्ति? यथा गोमूत्रिकाबन्धः अस्ति, तद्द्वयम् अत्र चिन्तनीयं। यथा सा
से ना ग म ना रम्भे। एकं तु अस्ति सा एवमस्ति खलु, सा से ना गमनारम्भे, ततः परं र से नासीत् अनारता, तारनाद जनामत्त धीरनाग मनामया इति अस्ति, इति तु अत्र लिखितम्। इदानीं कथं मूर्धबन्धः अस्ति तदस्ति एवं, सा से ना ग एवं एवं गन्तव्यं, सा से ना ग म न रम्भे इति प्रथमः पादः, र से ना सी द ना र त द्वितीयः पादः। तृतीयः पादः ता र ना द ज न म त। अंतिमः पादः धी र न ग म न म या एवम् अयमस्ति मूर्धबन्धः। कथं तत्र मृदङ्गे तथा भवन्ति, ऊर्ध्वभागे एवं भवन्ति, एवं तत्र तिष्ठन्ति, तस्यैव अयं प्रकाशः, अतः मूर्धबन्धः इति उच्यते। एवं बन्धप्रयोगः तत्र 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 दृश्यते, बहुधा एतैः कृतमस्ति। एवं संक्षेपतः महाकाव्यम् उक्त्वा अत्रैव विरम्यते। श्रीगुरुभ्यो नमः।